नमस्ते भगिनी, श्रूयते वा? खरी जलं चेत् सप्तमी एकवचनं खरी इत्युक्ते जलं षष्ठी एकवचनं चेत् प्रथम एकवचनं वाक्यं भवति खरी परे जलं स्थाने चर् आदेशः भवति सप्तमी एकवचनं धनाम् इति षष्टि बहुवचनं धन् इति धनः षष्टि एकवचनं धनः धनोः धनाम् इति षष्टि बहुवचनं अस्तु जलामिति बहुवचनं हरिपदे धनां स्थाने धन्यवाद। उमा भगिनी, श्रूयते वा? इणः सस्य शः पञ्चमी, इणः पञ्चमी विभक्ति, सस्य षष्टि, शः प्रथमः, इणः परस्य सस्यस्थाने शः भवति। चित्रं सकारस्य सकारस्य सस्य सकारस्य शः नाम अर्थात् सकारः आदेशः भवति। श्रूयते वा? यरः अनुनासिके अनुनासिकः, यरः षष्टि एकवचनम्, अनुनासिके सप्तमी एकवचनम्, अनुनासिकः प्रथम, यरः स्थाने, अनुनासिके परे, अनुनासिकः आदेशः भवति। अनुनासिके सप्तमी एकवचनम्, अनुनासिकः प्रथम, यरः स्थाने, अनुनासिके परे, अनुनासिकः आदेशः भवति। यरः स्थाने, अनुनासिके परे, अनुनासिकः आदेशः
नमस्कार भगिनी, श्रूयते वा? नः झलि अनुस्वारः इति अत्र नः षष्ठी एकवचनं, झलि सप्तमी एकवचनं, अनुस्वारः प्रथमा. तदा नः स्थाने झलि परे अनुस्वारः आदेशः भवति. नः इति षष्ठी, षष्ठी इति सप्तमी, नकारस्य स्थाने झलि परे अनुस्वारः आदेशः भवति. धन्यवादः महोदय, धन्यवादः. नमस्ते भगिनी, अकारान्तात् नपुंसकात् सोः अम्, अकारान्तात् पञ्चमी एकवचनं, नपुंसकात् पञ्चमी एकवचनं, सोः षष्ठी एकवचनं, अम् प्रथम एकवचनं, अकारान्तात् नपुंसकात् परस्य सोः स्थाने अम् आदेशः भवति. अकारान्तात् नपुंसकात् इति पञ्चमी एकवचनं, सोः वस्तुतः सु इति, यथा गुरुः गुरोः इति वदामः तथा सु इति तस्य सु इति यदस्ति तस्य सोः अम् आदेशः भवति. अकारान्तात् नपुंसकात् पञ्चस्य सोः तथा सु इति एकः प्रत्ययः अस्ति, तस्मिन् रूपे अग्रे पठामः. सुप्रत्ययस्य स्थाने अम् आदेशः भवति. धन्यवादः. अकारान्तनपुंसकलिङ्गात् परस्य सु प्रत्ययस्य तदेव सोः इति सोः स्थाने अम् आदेशः भवति. गणेशन् महोदय नमस्कारः, श्रूयते वा भगिनि? श्रूयते वा? डेहे डेहे आम् नेहे नेहे डेहे डेहे हा ने नेहे हा नेहे क्षम्यतां नेहे क्षम्यतां नेहे नद्यां निभ्यः नद्यां ज्ञेः षष्ठी विभक्ति एकवचनं, आं प्रथमाविभक्ति एकवचनं, नद्यां निभ्यः षष्ठी बहुवचनं, तत्र नदी आप् नि
पद त्रयः अस्ति अतः बहुवचनं नदी आप्नीभ्यः ओके नद्यानीभ्यः परे देहे ञेहे स्थाने आम् भवति बिन्दु न दृष्टवान् अतः एकः दोषः अभवत् क्षम्यताम् नदी आप नीभ्यः परस्य नेहे आम संयुक्तम आगमः नास्ति आदेशः एव दोषमस्ति आम इति आदेशः आदेश धन्यवादः अग्रिम अपि अहं वदामि तर्हि आप्नीभ्यः आम् आगमः भवति आदेशः नमस्ते भगिनी खरी सप्तमी विभक्ति एकवचनम् विसर्जनीयस्य षष्ठी विभक्ति एकवचनम् सह दशमा विभक्ति एकवचनम् विसर्जनीयस्य स्थाने खरी परे सह भवति खरी इति सप्तमी एकवचनम् विसर्जनीयस्य षष्ठी एकवचनम् धन्यवाद विसर्गस्य विसर्जनीयः इति विसर्गः एव विसर्गस्य वयं पठितवन्तः कुः विसर्जनीयानां ग्रन्थः विसर्गस्य विसर्जनीयः इत्यपि विसर्जनीयस्य स्थाने हरिपरे सकारः आदेशः विसर्जनीयस्य स्थाने हरिपरे सकारः आदेशः भगिनी नमस्ते अतः रो उ अति अवर्णात् परस्य ओके अतः पञ्चमी एकवचन रोः षष्ठी एकवचन ऊः प्रथमा एकवचन अति सप्तमी एकवचन अवर्णात् परस्य रु वर्णस्य उ आदेशः भवति अतिपरे अति मीन्स् ओन्ली वन् अ राइट तस्य विषये अस्मिन् अग्रे पठ्यते इदानीं अस्ति इति स्वीकुर्मः अस्ति इत्युक्ते किम् इति अग्रे वयं ज्ञास्यामः अतः पञ्चमी एकवचनं रोः षष्टिः उः इति प्रथमा उ उकारः प्रथमा अति इति सप्तमी एकवचनम् अतः परस्य
धन्यवाद। आम सम्यक् धन्यवाद। अतः अति पंचमी पंचमी पुनः रु इति षष्ठी अतः परस्य रु रुकारस्य स्थाने अति पर परवर्णः रुकारस्य स्थाने उकारः आदेशः भवति। धन्यवाद। रमा रामचंद्र नमस्कार भगिनी। नमस्कार। दहा धे लोपः दह षष्ठी एकवचनं धे सप्तमी एकवचनं लोपः प्रथमा दह स्थाने धे परे लोपः भवति इति वाक्यं। दह हकारस्य स्थाने हकारे परे लोपः भवति। हकारे परे हकारस्य स्थाने हकारे परे लोपः भवति लोपः भवति। रामनाथन् रामनाथन् महोदय श्रूयते वा? आमः सर्वनाम्नः षुट् आमः षष्टि एकवचनं सर्वनाम्य सर्वनाम्नः पञ्चमी एकवचनं षुट् प्रथमा एकवचनं सर्वनाम्नः परस्य आमः स्थाने षुट् आगमः षुट् आदेशः भवति। इण्डिकेशन् इति भवति आगमः कदाचित् आगमः न भवेत् कदाचित् आदेशः अपि स्यात् परन्तु एकं सामान्यतः वयं ज्ञातुं शक्नुमः सकारः सकारः अथवा मकारः अन्ते अस्ति चेत् आगमः स्यात् अत्र टकारः सुप् इति आगमः सर्वनाम्नः परस्य आमः सुप् आगमः भवति। श्रूयते वा?
श्रीदेव विच वन मैडम प्रति प्लस आय प्रत्यय इको एनचि इति सूत्रम् सूत्र अनुसारेण इकारस्य स्थाने ई आदेशः भवति ई प्लस अ य भवति प्रत्ययः नमस्कार भगिनी श्रूयते वा बहुषु अधिक एकः अत्र इको यणचि सूत्रेण उकारस्य अनन्तरम् एकारः भवेत् तत्र उकारस्य स्थाने तत्र उकारस्य स्थाने वकारादेशः भवति बहुष्वेकः इति नमस्कार नमस्ते भ्रातृ धन उक्ति भ्रात्रोक्ति इको यणचि इति उकारे परे ऋकारस्य रेफादेशः नमस्कार भगिनि श्रूयते वा गम्लु प्लस् इति इको एणचि इति सूत्रेण इकारे इकारे परे लुकारस्य लकारादेशः भवति गम्लिति आम् आं भगिनि नमस्कारः वधु प्लस् ऐश्वर्यं वधु प्लस् ऐश्वर्यम् इकर्णचि इति सूत्रेण ऐकारे परे उकारस्य स्थाने वकारादेशः पदं भवति वध्वैश्वर्यम् किम् उक्तवती भवती जननी इको एणचि इति सूत्रेण आकारे परे ईकारस्य यकारादेशः
जनन्याः पूर्णिमा हरि एकः प्रश्नः अस्ति, कथं जानीमः आगमः वा आदेशः वा इति? तदेव यथा भगिन्या पूर्वमे उक्तं, वयं व्याख्यानतः वा पुस्तकं पठन् जानीमः. सामान्यम् एकं इण्डिकेशन् भवति मकारः सकारः तकारः इति अन्ते भवति चेत् आगमः भवति. यथा कोऽपि अन्यत् मध्ये सन्ति वा सन्ति चेत् न्यूट् कुर्वन्तु, तस्यापि प्रतिध्वनिः क्षम्यतां मध्ये आगच्छामि. ध्वनिः सम्यक् नास्ति, सर्वैः निवेदनं करोमि ये म्यूट् करोतु. तस्यापि अन्यूट् मध्ये आसीत् अतः एव समस्या स्यात्. यदि अन्यूट् मध्ये सन्ति चेत् कृपया सर्वे म्यूट् मध्ये स्थापयन्तु. प्रश्नः आदेशः आगमः कथं जानीमः इति. आगमः ज्ञातुम् एकः उपायः अस्ति, यथा लुप् इति अस्ति, एवं लुप् इति स्वयं सूट् इदानीम् उक्तवन्तः सूट् इति अस्ति, लुप् इति अस्ति. सो तकारः अथवा मकारः सकारः एते वर्णाः अन्ते भवन्ति चेत् आगमः भवितुम् अर्हति. आदेशः तु एतत् विहाय सन्ति चेत् ते आदेशः भवति. एतत् सामान्यतः वयं जानीमः व्याख्यानम् अथवा पुस्तकतः एव ज्ञातुं शक्यते. स्थाने अन्तरतमः सूत्रं वचनीयं वा? अत्र स्थानेऽन्तरतमः इति परिभाषासूत्रं, तस्य आधारेण एव वयं इकारस्य स्थाने यकारः अथवा उकारस्य स्थाने मकारः इति तस्य आधारेणेव कुर्मः. परन्तु सामान्यतः कः नियमः इत्युक्ते विधिसूत्रं कृत्वा विधिसूत्रमेव वयं निर्देशं कुर्मः. विधिसूत्रस्यैव निर्देशः क्रियते, परिभाषासूत्रस्य अपेक्षा नास्ति. परन्तु आधारः तस्य अपेक्षा अथवा तस्य आधारः तु अस्ति. Oh.
नमस्ते भगिनी, कैन यू काइंडली शो द पेज ऑफ द लेसन वी कवर्ड वेयर द कोड फॉर फाइंडिंग आउट विच इज एन आगमा विच इज एन आदेश वी कैन सी आई एम नॉट एबल टू लोकेट दैट पेज. Did you hear me? Yeah, I heard you. You want me to show it now? If you can, please, because it is a bit confusing for me. सकारः अस्ति चेत् आगमः अन्यथा आदेशः इति वयं स्वीकुर्मः अग्रे यदा यदा अग्रे पठामः तदा न Actually, madam, Sharada Bhagini, actually your voice is not very clear today. Your voice quality is not like usual. Today it is very muted and I can't distinguish what you are speaking. Okay, actually somebody was an unmute in There is some distortion today. No, I just saw somebody was an unmute then also. Probably that could be the reason. यथा भगिन्या उक्तं वयम् उदाहरणानि एकवारं पश्यामः चेत् नुम् इत्यस्ति सुप् इत्यस्ति लुक् इत्यस्ति एते सर्वे आगमाः लुक् इत्यस्ति सो तेन ज्ञायते आगमः इति अन्यथा अन्यत् सर्वं इकारः एवम् अन्य सामान्यवर्णाः यदि प्रथमविभक्त्यां विभक्तौ अस्ति चेत् ते आदेशः इति ज्ञातुं शक्नुमः यदा वयम् अग्रे अग्रे अभ्यासं कुर्मः तदा ज्ञायते सामान्यतः एतदेव सूप् इत्यादिकम् अस्ति तकारः लुक् इत्युक्ते आगमः एवं लुक् इत्यादिकम् अस्ति सुक् इति अस्ति सुगागमः अस्ति सो तकारः अन्ते अस्ति चेत् तद् आगमः लुक् इति अस्ति सुक् इति अस्ति समाप्यामः पुनः वदामि मकारः तकारः ककारः म ट स एते वर्णाः सन्ति चेत् आगमः हेडफोन् अन्ति बट् ऐ एम् नाट् श्योर् वै द प्रोब्लम्
धन्यवाद।